त्वयाग्ने मेधाविनं कुरु। गुरु ब्रह्मा गुरु विष्णु गुरुरेव महेश्वरः गुरुसाक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। नीलाचल निवासाय नित्याय परमात्मने बलभद्र सुभद्राभ्यां जगन्नाथाय ते नमः। सदाशिव समारंभां शंकराचार्य मध्यमाम् अस्मदाचार्य पर्यन्तां वन्दे गुरु परम्पराम्। परिवारस्य महामान्याः सदस्याः विद्वांसः शास्त्रीक प्रवीणाः आचार्याः भगवद्विधानां विदुषां साक्षात् आशीर्वादेन शारदाम्बिकायाः परोक्षाशीर्वादेन च व्यासश्री ज्ञानदीप प्रवाह इदानीं यावत् प्रचलिता अस्ति। प्रायशः भवन्तः जानन्ति यत् प्राक् एव करुणासमये इयं यात्रा प्रचलिता अस्ति। प्रथमक्रमे प्रायशः सर्वेषां शास्त्राणाम् उपरि सामान्यतया एव पर्यालोचनम् अस्माभिः कृतं, यत्र नेट् PhD कृते छात्राणां गवेषकाणां कृते उपकारः स्यात्। द्वितीयपर्याये विशिष्टं व्याख्यानम् अस्माभिः पर्यालोचितं। काव्यमार्गे प्राचीन काव्यानि आश्रित्य प्रायशः 50 व्याख्यानानि एवं अर्वाचीन काव्यानि आश्रित्य 50 व्याख्यानानि एव अस्माभिः आयोजितानि। तृतीयपर्याये इदानीं भारतस्य शिक्षानीति नवीन शिक्षानीति मध्ये भारतीय ज्ञान परंपरायाः उपयोगिताम् उपरि सर्वत्र चर्चा चलति। तमेव मनसि निधाय इदानीन्तन संस्कृत क्षेत्रे यत् गवेषणं प्रचलति तत्रैव गवेषणायां के विषयाः आधुनिक समाजस्य प्रति उपकारकाः भविष्यन्ति, तत्र गवेषणायां फलितांशरूपेण प्राचीन भारतीय ज्ञानं परंपरा कीदृशी उपकारिणी स्यात् इति मनसि निधाय इदानीं पुनश्च भारतीय ज्ञान परंपराम् आधारीकृत्य शतव्याख्यानानाम् आयोजनम् अस्माभिः क्रियते। अस्य प्रथमपक्षे अस्माभिः एव श्रुतं सामान्यतया आचार्य किशोरचन्द्र पाणिवर्याणां मुखारविन्द भारतीय ज्ञान परंपरायाः परिषद। द्वितीयपर्याये अस्माभिः श्रुतं धर्मस्य स्वरूपम् आचार्यः ललित कुमार साहू महोदयाः एव विषयम् उपस्थापितवन्तः। अद्य तु अस्माकम् अत्यन्तं सौभाग्यं गुरुः शास्त्र मार्गे ये तावत् सिंहवत् संचरन्ति निर्भयम्। कुत्राचित् शास्त्र ग्रंथि छेदने शास्त्र ग्रंथि मोचने भीतिः नास्ति। तादृशाः विद्वांसः अस्माभिः सह अद्य सम्मिलिताः सन्ति। पंडित परंपरायाः उत्तराधिकारेण वयं तावत् अनिमः। इमे भवन्ति उत्तराधिकारिणः आचार्यः कमलेशचन्द्र मिश्र महोदय। कमलेशचन्द्र मिश्र महोदयानां पितृपादाः महान् विद्वांसः आसन्। वयं सर्वेषाम् आशीर्वादं प्राप्तवन्तः। पुर्यां ये तावत् पठन्ति स्म सर्वेषाम् उपरि तेषां विदुषाम् आशीर्वादः आसीत्। इमे तु तेषां पुत्राः एवं न्यायशास्त्रे काव्यशास्त्रे धुरीणः सन्ति। अद्य सामान्यतया एव अस्माभिः ते प्रार्थिताः सन्ति न्यायदर्शनस्य परिचयः, अर्थात् न्यायदर्शनस्य के विषयाः सन्ति, केषु केषु विषयेषु गवेषणम् अपेक्ष्यते, यत्र तु भारतीय ज्ञान परंपरायाः प्रकाशः सम्पूर्ण विश्वस्य। अतः अद्य अस्माकम् इदम् आयोजनम् आचार्य हरिकृष्ण सत्पथि महोदय अस्माकं तु कल्पपटतुल्याः, तेषाम् आशीर्वादेन वयं कार्यक्रमं परिचालयामः। साक्षात् ते आगत्य अत्र स्वकीयम् आशीर्वचनं प्रयच्छन्ति। मान्यः प्रमोदचन्द्र मिश्रवर्याः काव्यशास्त्रे धुरीणः विद्वांसः, ये कारयति प्रतिभावन्तः भावयति प्रतिभावन्तः। ते तु महता समेन सानन्दवान् आनन्दयितुं ध्वनिमार्गे सदा सर्वदा प्रयत्नं कुर्वन्ति। आचार्य प्रमोदचन्द्र मिश्रवर्यः स्वागतभाषणार्थम् अत्र विद्यन्ते। आचार्यः प्रशान्तकुमार महला महोदय संयोजकत्वेन कार्यम् एव परिचालयन्ति। आचार्यः रायगंज विश्वविद्यालयस्य प्रशासनिकपदे मुख्यपदे च तिष्ठन्ति। ते सन्ति दुर्गाशरण रथ महोदय शृङ्गेरी प्रदेशात् एव अस्माभिः सह संयुक्ताः सन्ति। आचार्यः एव वैदिकमङ्गलाचरणेन अस्माकं विघ्नं निवारयिष्यन्ति। उमाकान्त महोदय अस्माकं निर्देशकाः सन्ति। एते तु अस्माकं तस्य सदस्याः।
पुनश्च अस्माकं परिवार अतिथिरूपेण एव समागताः सन्ति, सदा सर्वदा अस्मान् प्रोत्साहयन्ति। केरल प्रदेशतः, हरियाणा प्रदेशतः, बिहार प्रदेशतः, बेंगाल प्रदेशतः एव बहवः विद्वांसः। अतएव सर्वेषां कृते एकेन वाक्येनैव स्वागतं व्याहृत्य अहं सम्राट महोदय मनोरन्दे ते वैदिक मंगलवाक्यम् उपस्थापयन्तु। ततः प्रकाण्ड कुमार महोदय कार्यक्रमम् अग्रे साधयिष्यन्ति। धन्यवादाः। श्री गुरुभ्यो नमः। हरि ओम्। अध्यवोचदधिवक्ता प्रथमो दैव्योऽभिषक् अहेग्गश्च सर्वान् जम्भयन् सर्वाश्च यातु धान्यो धराचिः परासुव असौ यस्ताम्रो अरुण उत बभ्रसो मङ्गलाः ये चैनग्नो रुद्रा अभितो दक्षसरिता सहस्रसो ईशाग्नो हेळ ईमहे असौ यो वसर्पति नीलगिरीवो विलोहितः उतैनं गोपा अदृश्रन्नदृश्रन्नदहार्यः सदृष्टो मृळयातिनः नमोऽस्तु नीलगिरीवाय सहस्राक्षाय मीदृशे अथो ये अस्य सत्त्वानो हरेभ्यो करन्नमः। हरिः ओम्। नीलाचलनिवासाय नित्याय परमने बलभद्र सुभद्राभ्यां जगन्नाथाय ते नमः। अयिमन्यः महर्षि व्यासदेव राष्ट्रीय प्राच्य विद्या गवेषणा केन्द्र पक्षतः समायोजितः काव्य व्याख्यानमालायाः सभापतयः अस्माकं समेषां गुरवः प्रातस्मरणीयाः आचार्याः वाग्मिनः भारतमातुः योग्यपुत्रेषु अन्यतमाः भारतायनं विश्वायनं प्रभृतीनां महाकाव्यानां रचयितारः आचार्य हरेकृष्ण सत्पथि महोदयाः येषाम् आशीर्वचनेन अनुप्रेरणया अयं कार्यक्रमः प्रचलति। भवन्तः श्रुतवन्तः। इदानीं शतकाव्य व्याख्यानमालायाः अयं भवति तृतीय पर्यायः व्याख्यानपरम्परा। अत्र अस्माकम् आचार्याः सभापतयः ते वचनम् अस्माकं समेषां कृते यच्छन्ति इति हेतोः तेषां चरणकमलयोः नतिततिः विनिवेदयामि। पुनश्च अपरे जे भवन्ति अस्माकम् आचार्याः प्रातस्मरणीयाः साहित्यसाहित्येषु कृतभूरि परिश्रमाः आशु कवयः तलस्पर्शिणः विद्वांसः प्रमोदचन्द्र मिश्र महोदयाः येषां विशिष्टा काचित् शैली स्वागतं कुर्वन्ति कविता माध्यमेन। तेषां चरणकमलयोः अपि अहं कार्यक्रमस्य प्रारम्भे प्रणतिततिः विनिवेदयामि। पुनश्च महदिदं सौभाग्यं यथा भवन्तः अस्माकं समन्वयकाः आचार्याः बुद्धेश्वर षडङ्गिनः उक्तवन्तः अस्माकं महत् सौभाग्यम् अद्य आधारपुरुषरूपेण ये अत्र विराजन्ते ते भवन्ति न्यायशास्त्रेषु कृतभूरि परिश्रमः। केवलं न्यायशास्त्रेषु ते अपि आशु कवयः भवन्ति। झटित्येव विरचय्य तत्र उपस्थापयितुं ते समर्थाः सन्ति इति हेतोः महत् सौभाग्यम् अस्माकं छात्राणाम् अत्र ये सर्वे गवेषकाः मार्गनिर्देशकाः अत्र सन्नद्धाः सन्ति। अस्माकम् आधारपुरुषाणां मुखारविन्दात् अद्य वयं शृणुमः न्यायशास्त्रस्य परिचयः। न्यायशास्त्र परिचयः अद्य तेषाम् आलोच्य विषयः इति हेतोः व्यासश्री परिवार पक्षतः महोदयानाम् अहं स्वागतं करोमि। तेषां चरणकमलयोः नतिततिः विनिवेदयामि। पुनश्च शृङ्गेरी प्रदेशः अस्माकम् अनुजकल्पाः दुर्गाशरणरथ महोदयाः प्रतिरविवासरम् अत्र आगत्य कार्यक्रमस्य निर्विघ्न परिसमाप्त्यर्थं वैदिक मंगलाचरणं कुर्वन्ति इति हेतोः व्यासश्री परिवार पक्षतः तेषामपि अहं स्वागतं करोमि। अत्र उपस्थिताः भारतवर्षस्य विभिन्न प्रदेशतः विद्वांसः अत्र महता औत्सुक्येन अत्र विराजन्ते।
अस्माकं आधारपुरुषाणां मुखारविन्दात् न्यायदर्शनस्य परिचय वा न्यायशास्त्र परिचय विषये ते श्रोष्यन्ति इति हेतोः वयम् इदानीम् अग्रे गच्छामः। इदानीम् अहम् अनुरुन्धे अस्माकम् आचार्यान् प्रमोदचन्द्र मिश्र महोदयान् अत्र उपस्थितेभ्यः सर्वेभ्यः आनुष्ठानिकरूपेण ते स्वागतं कुर्वन्ति इति। आचार्यः। चतुर्मुख मुखं भोज वनहंस वधुर्मम मानसे राजतं नित्यं सर्वशुक्ला सरस्वती। परमवन्दनीयाः अध्यक्षपादाः उपस्थिताः सर्वे विश्वविख्याताः वाग्मिनः विद्वांसः गवेषकाः तथा संस्कृतानुरागिणः विद्वत्तल्लजाः अस्माकं परमं सौभाग्यं व्यासश्री नामकम् अनुष्ठानम् इदं प्रतिरविवासरम् अपूर्वं किमपि वस्तु विशेषम् उपस्थापयति यत्पक्षतः समग्र विश्ववासिनः उपकृताः भवन्ति। न केवलं उपकृताः भवन्ति अपितु अस्माकम् आगामी कालस्य सर्वे योद्धारः संस्कृत युद्धार्थं प्रस्तुताः भवन्ति। एतदर्थम् एवं भूतस्य अनुष्ठानस्य कृते वयं कार्तज्ञं विनिवेदयामः। न केवलम् एतत् अपि एवं भूतस्य अनुष्ठानस्य जन्महत्वं तत् केवलम् आदौ वक्तव्यम् अध्ययनं कृते। एवं भूताः अध्यक्षाः अस्माकं कृते प्राप्ताः सन्ति जे विश्वविश्रुताः समग्रे धरे यत्र कुत्रापि संस्कृतं नाम नीयते नाम तेषां नाम एव आदौ आयाति। एवं भूतानां अध्यक्षवर्याणां कृते कार्यक्रमस्य प्रारम्भे वयं स्वागतवचांसि विनिवेदयामः। विश्वविख्यात कीर्तिना मध्यक्षाणां सुमेधसां श्रीहरे कृष्ण विदुषां स्वागतं मंडपे। विश्वविख्यात कीर्तिनाम एवं भूतानां अध्यक्षवर्याणां कार्यक्रमस्य प्रणाम पुरस्सरं वयं स्वागतं सुस्वागतं विनिवेदयामः। पुनश्च अस्माभिः प्राप्ताः सन्ति न्यायस्य सुविख्याताः विद्वद्धौरेयाः आचार्याः कमलेशमिश्रशर्माणः। तेषां कार्यक्रमस्य प्रारम्भे वयं स्वागतं कुर्मः। जे न्यायशास्त्रस्य परिचयं प्रदास्यन्ति किं तवेव परिचयाः तेषां दर्शनादेव वयं न्यायशास्त्रस्य परिचयं प्राप्नुमः। तेषां कण्ठतः साक्षात् श्रोतुम् अस्माकं परमं सौभाग्यमद्य जायते। समग्रः देशः तेन उपकृतो भविति नात्र संशयलेशः। अतः एवं भूतानां आधारपुरुषाणां विज्ञवर्याणां वयं स्वागतं कुर्मः। श्रीकमलेशमिश्राणां न्यायशास्त्रविदां सतां सादरं स्वागतं कुर्वे व्यासश्री ज्ञानमण्डपे। अस्मिन् ज्ञानमण्डपे एवं भूतानां विद्वद्धौरेयाणां वयं स्वागतं सुस्वागतं व्याहरामः। पुनश्च अस्माकं जे समन्वयकाः बुद्धेश्वर षडङ्गिनः एते प्रत्यहं अमृतं पिबन्ति। भवन्तः कथयिष्यन्ति अमृतं कथं प्राप्नुवन्ति? अरे एव तेषां कृते अमृतं कर्मरूपं अमृतम् एते प्रत्यहं पिबन्ति एवं निरन्तरं कर्म कुर्वन्ति यस्य फलं प्राप्नुमः। प्रति रविवासरं विद्वद्धौरेयाणां मुखदर्शनं वयं कुर्मः। तेषां ज्ञानराशिं वयं नमः। अत्र कारणं भवति एतेषां एव कर्मामृतपानं। जे तावत् एवं कर्मामृत पिबन्ति बुद्धेश्वर षडङ्गिनः
समन्वयक वर्ज्याः जेषां कृते अन्यत् किमपि पानं नास्ति, अन्यत् किमपि भोजनं नास्ति, दिवारात्रं ये यतन्ते ते कदा खादन्ति कदा च पिबन्ति, न किमपि खादन्ति न किमपि पिबन्ति, केवलं कर्मामृतं एव पिबन्ति। अतः कर्मामृत सुतृप्तानां कवीनां शुद्धचेतसां स्वागतं तीक्ष्ण बुद्धिनां बुद्धेश्वर षडंगिनां कर्मामृत सुतृप्तानां कर्मामृतेन तृप्तानां पुनः एते कवयः बुद्धेश्वर षडंगिनः शुद्धचेतसः सन्ति। न केवलं एतत्, तीक्ष्ण बुद्धयः सन्ति। नो चेत् एवं भूतानां समग्र विश्वस्य विदुषां प्रीतिपात्रता कदापि न संभवेत्। अतः कर्मामृत सुक्तानां कवीनां शुद्धचेतसां स्वागतीक्ष्ण बुद्धीनां बुद्धेश्वर षडंगिनां संयोजकाः सन्ति प्रशांत कुमार महला महोदयः, जे स्वच्छाहं सानन्दं कार्यक्रमं संयोजयन्ति। अतः प्रशांत महलाख्यानां योजकानां विपस्थितां सस्नेहं स्वागतं कुर्वे व्यासश्री दिव्य मंडपे। न केवलं एतत् अपितु समग्र धरण्याः विद्वांसः तत्र एकत्रिताः सन्ति, सम्प्रति उत्कण्ठिताः सन्ति अस्माकम् आचार्याणां कण्ठतः न्यायतत्त्वं श्रोतुम्। अतः एवं भूतानां विद्वद्वरां किं स्वागतं न कर्तव्यं, क्रियत एव। सभायां रसतां तेषां देवभाषानुरागिणां साल्हादं स्वागतं कुर्वे व्यासश्री मंडपेऽधुना। अतः देवभाषानुरागिणः एते सन्ति विद्वद्धौरेयाः, अस्माभिः सह सन्ति। समग्र विश्वस्य सर्वेषां स्वागतं सुस्वागतं। जयतु भारतं, जयतु संस्कृतम्। वयं कृतकृत्याः आचार्याः तां स्वागतवचनेन वयं सर्वे समृद्धाः। इतः पूर्वं या बहुवारम् उक्तं साक्षात् सरस्वती अस्माकम् आर्याणां कण्ठे निवसति इति हेतोः ते झटित्येव श्लोकान् विरचय्य अत्र उपस्थितेभ्यः सर्वेभ्यः स्वागतं कुर्वन्ति। तथा ते उक्तवन्तः अस्माकं समन्वयकाः भवन्ति छात्रवत्सलाः। इतः पूर्वं गवेषणाधारा इति कार्यक्रमं ते आयोजितवन्तः। इदानीम् अस्माकं राष्ट्रिय शिक्षानीतौ वर्तते भारतीय छात्राणां कथम् अत्र उपकारः भविष्यति एतत् सर्वं मनसि निधाय ते भारतीय ज्ञान परम्पराम् आधारीकृत्य शतव्याख्यानमालायाः प्रारम्भं कृतवन्तः। इति हेतोः व्यासश्री परिवारपक्षतः तेषाम् अत्र अहं स्वागतं करोमि। भवन्तः सर्वे जानन्ति यथा अस्माकम् आचार्याः उक्तवन्तः विश्वविकृतयः भवन्ति अस्माकं सभापतयः आचार्याः हरेकृष्ण सत्पथी महोदयाः, जेषाम् अनुकम्पया जेषां प्रेरणया अयं कार्यक्रमः प्रचलति। इदानीम् अहम् अनुरुन्धे आचार्यान् हरेकृष्ण सत्पथी महोदयान् वचन प्रदान पुरस्सरम् अस्य कार्यक्रमस्य उद्देश्यं रहस्यं बीजम् एतत् सर्वम् उपस्थापयन्तु इति। आचार्यः। भाईना सारे देखा जाओ ना लेफ्ट करिए चिंती प्राय बोधे से गाड़ी के थिले तो ठीक अछि हमर सार कमलेश सर आरंभ करू। अस्तु तर्हि अस्माकं सभापतयः कार्यव्यस्ताः सन्ति। यदा आगमिष्यन्ति तेषाम् आशीर्वचनं वयम् अवश्यमेव स्वीकुर्मः। इदानीं वयं प्रकृतम् अनुसरामः। यथा भवन्तः श्रुतवन्तः न्यायशास्त्रेषु कृतपरिश्रमाः अस्माकम् आधारपुरुषाः कमलेश मिश्र महोदयाः इदानीम् अनुरुध्यन्ते। ते तेषां विषयम् उपस्थापयन्तु। तेषाम् अद्य विषयः वर्तते भारतीय न्यायदर्शनस्य परिचयः। आचार्यः।
ओम नीलाचल निवासाय नित्याय परमात्मने बलभद्र सुभद्राभ्यां जगन्नाथाय ते नमः। सरस्वत्यै नमो नित्यं भद्रकल्यै नमो नमः। वेद वेदान्त वेदांग विद्यास्थानेभ्य एव च। मन्याः अत्र उपस्थिता सर्वे देवस्वरूपाः विद्वांसः विशेषतः अस्यां चर्चायां जे सभापतित्वम् आदधाना विराजन्ते ते भवन्ति विश्वविख्याताः प्रशासकाः कवयः अस्मदग्रजाः वस्तुतः विद्यातपोभास्वराः कविवराः हरे कृष्ण शतपथि महोदयाः आद्य प्रवराः तेषां चरणजुगले मदीया नतितति। अत्र विराजन्ते अस्मदीया आचार्याः वस्तुतः कविपुङ्गवाः ते भवन्ति नाम्ना प्रमोद मिश्र महोदयाः साहित्यशास्त्रे कृतभूरि परिश्रम विनयावताराः तेषां कृते मदीया प्रणतिततिः। मन्याः अत्र समन्वयकाः वर्तन्ते अस्मदीया शिष्याः वस्तुतः तीक्ष्णबुद्धयः अस्माकं विशिष्टाः विद्वांसः बुद्धेश्वर षडङ्गी महोदयाः तेषां मङ्गलमहं कामये। अत्र संयोजकत्वेन जे विराजन्ते तेपि अस्माकं शिष्याः वस्तुतः प्रसिद्धा विद्वांस आचार्याः श्रद्धेयाः प्रशांत कुमार महोला महो। अत्र मंगलाचरणं जे कृतवन्तः ते भवन्ति दुर्गाचरण रथ महोदयाः प्रख्याताः ते कृते शुभेच्छा ततिः। अत्र अपरे जे वर्तन्ते सर्वेपि अस्माकं नमस्याः देवस्वरूपाः अमृतपुत्राः। मान्याः जानन्ति भवन्तः सर्वे अद्य आलोच्य विषयः वर्तते न्यायशास्त्र परिचयः इति। तत्र मदीया सरस्वती काचित् प्रवृत्ता भवति। मन्याः श्रेयोर्थिनः भवन्तः सर्वे जानन्ति भारतीयानां पुरुषार्थ चतुष्टयं विद्यते धर्मार्थ काम मोक्ष भेदेन इति। तत्र ज अंतिम पुरुषार्थ अथवा चरम पुरुषार्थ उच्यते स एव पुरुषार्थ अस्माकं मोक्ष इति। अतएव अस्यैव पुरुषार्थ चतुष्टयस्य पंथाः द्विविधः भवति। एक तत्र दृष्टपन्थः अपरस्तावत् भवति अदृष्टमार्गः। तत्र दृष्टमार्ग विषये शास्त्राणां प्रवृत्तिर्नास्ति। तत्र किं भवति मलिनः स्नायात् बुभुक्षितः अस्न्यात् जपति स स्वयमेव स्नानं कर्तुं गच्छति। जः तावत् बुभुक्षितः भवति स स्वयमेव खाद्यं गृह्णाति। तत्र गृहे अस्माकं वृद्धादीनां व्यवहार एव हेतुतया विराजते। परन्तु यद् अदृष्टं वर्तते अस्माभिः द्रष्टुं न शक्यते। यथा स्वर्गः वर्तते वा न वा मुक्तिः वर्तते वा न वा। अतएव अदृष्टे स्वर्गापवर्गे शास्त्रमेव अस्माकं चक्षुः। कुतः अस्माकम् उपायान्तरं नास्ति तद् ज्ञातुं। ये योगिनः भवन्ति ते योगप्रभावात् अदृष्टम् अपि ज्ञातुं समर्थाः भवन्ति। वयं तु जो न योगिनः अतएव अदृष्टदर्शनार्थम् अस्माकं शास्त्रमेव चक्षुः। यथा चक्षुषा कश्चन जनः सर्वं पश्यति लौकिके तथैव शास्त्रम् अस्माकं चक्षुस्वरूपं। तेनैव शास्त्रेण अस्माकम् अदृष्टज्ञानं भवति। अतः शास्त्रम् अस्माभिः सर्वैः अयोगिभिः अध्येतव्यमिति। मन्याः अस्मिन् संसारे चत्वारः पुरुषाः वर्तन्ते। अज्ञाः संदिग्धाः विपर्यस्ताः निश्चितमतयः। जे अज्ञा भवन्ति
तेषाम् अज्ञता वर्तते, जे संदिग्धा भवन्ति तेषां सन्देहः वर्तते, पुनश्च जे विपर्यस्ता भवन्ति तेषां मिथ्या ज्ञानं वर्तते। यः निश्चितवती स एव मुनिपदवाच्य, स एव शास्त्रेण एतेषां तावत् नाम अज्ञानम् अज्ञतां, संदिग्धानां सन्देहं, विपर्यस्तानां तावत् विपर्यासं तावत् नाशयति ज मुनिवाच्य निश्चितमति। तत्र शास्त्रे तेन किं सिद्धं? शास्त्रम् अस्माकं चक्। अतएव तत् अदृष्टं तत्त्वं वर्तते, तत्र शास्त्रं तावत् चक्षुरूपं कर्म करोति। अन्यतमं भवति दर्शनशास्त्रम्। दर्शन शब्दस्य द्विधा निष्पत्तिर्भवति। दृश् धातु वर्तते, तत्र करणार्थक ल्युट् प्रत्यय द्वारा दर्शन शब्द निष्पत्ति, दृश् धातोः अनन्तरं भावार्थक लुट् प्रत्यय द्वारा दर्शन शब्दस्य निष्पत्ति। करणार्थक दर्शन शब्दः वस्तुतः भवति। कुतः? दृश्यते ज्ञानत्वम् अनेन इति दर्शनम्। मन्यास्त्रेषु यत् अन्यतमं वर्तते तत्तावत् न्याय। अस्मिन् अस्माकं भारतीय परंपरा विशेषे दर्शनं द्विविधं भवति। तत्र भवन्तः सर्वे समृद्धा भवन्ति, जानन्ति च तत्तत्त्वं। नास्तिक दर्शनम् आस्तिक दर्शनम्। मूलं कारणं जे वेद प्रामाण्यं न स्वीकुर्वन्ति ते नास्तिकाः भवन्ति, जे वेद प्रामाण्यं स्वीकुर्वन्ति ते आस्तिकाः भवन्ति। आस्तिकाः तत्र षड्विधा भवन्ति। वैशेषिक, सांख्य, योग, मीमांसा, वेदांत, दर्शन दर्शनात् तुम वयं समर्थाः। तदनन्तरं नास्तिकाः अपि सन्ति, तेषां दर्शनम् अपि षड्विधं भवति। मुख्यतः त्रिविधं: चार्वाक दर्शनं, जैन दर्शनं, बौद्ध दर्शनं। किन्तु बौद्धस्य चत्वार सम्प्रदायाः: वैभाषिक, सौत्रान्तिक, योगाचार, माध्यमिक भेदात्। अतएव संकलनेन नास्तिक दर्शनम् अपि षड्विधं भवति। इदानीं प्रकृतम् अनुसरामः। आत्मा वा अरे द्रष्टव्यः, श्रोतव्यो मंतव्यो निदिध्यासितव्यः इति श्रुति। बृहदारण्यक उपनिषद इदं वदति तत्त्वम्। अभिप्राय कः? आत्मादि पदार्थ साक्षात्कार एव अस्माकं परम पुरुषार्थस्य मोक्षस्य हेतु एव भवति। अतएव तत्र साक्षात्कार पदेन अस्माभिः तत्त्वज्ञानं ग्रहीतुं शक्यते। उच्यते आत्मा वा अरे द्रष्टव्यः, श्रोतव्यः, मंतव्यः, निदिध्यासितव्यः इति। मान्या उपासना त्रयं वर्तते। प्रथमा जा उपासना सा भवति श्रवणरूपा उपासना। द्वितीया जा उपासना सा भवति मननरूपा उपासना। तृतीया जा उपासना भवति सा तावत् निदिध्यासन रूपा उपासना। अतएव श्रवणरूपा जा उपासना बहुषु शास्त्रेषु श्रुति स्मृति इतिहास पुराणादिषु आत्मचर्चा वर्तते। अतएव प्रथमतः आत्म विषय अस्माकं श्रवणम् आवश्यकं शास्त्रानुसारम्। द्वितीया जा उपासना वर्तते सा एव अत्र प्रसंगे महत्त्वम् आवहति। द्वितीया उपासना मननम्। मननं नाम सद् हेतुभिः अनुचिन्तनम्। अनुचिन्तनं नाम यथार्थानुमानम्। अतएव यथार्थानुमान रूपा उपासना अत्र ग्राह्या। अनुमानं यद् भवति
अनुपश्चात् मानम प्रमाणम अनुमानम अनुमान यदुच्यते तदेव वस्तुतः न्यायशास्त्रम्। अनुमानम् उच्यते कीदृशम् अनुमानम्? अनुमानम् भवति प्रत्यक्षागमाश्रितम् अनुमानम्, अर्थात आश्रित शब्दस्य अत्र अर्थ भवति अविरोधी। जद अनुमानम् प्रत्यक्षस्य विरोधी न भवति, जद अनुमानम् तावत् आगमस्य विरोधी न भवति, तदेव अनुमानम् अनुमानपदवाच्यम्। तत्र अनुमानस्य अपरम् अपि नाम वर्तते अन्वीक्षा, परीक्षा, अन्वेषणम्, आन्वीक्षिकी इत्यादि। इयम् आन्वीक्षिकी एव न्याय विद्या। अंगानि वेदाश्चत्वारः मीमांसा न्याय विस्तर धर्मशास्त्रम् पुराणम् च विद्या हेता चतुर्दश इति। अत्र आन्वीक्षिकी यदा उच्यते तदा न्याय विद्या इति अस्माभिः उच्यते। न्याय विस्तर पदेनापि न्याय न्यायभाष्यकारेण उच्यते तो नाम न्यायः प्रमाणैरर्थ परीक्षणं न्यायः। अस्य न्याय सूत्रस्य कर्ता भवति महर्षि गौतमः। अस्मिन् न्याय दर्शने तावत् 5 अध्यायाः सन्ति। प्रत्यध्यायम् आह्निकद्वयम्, अतएव 10 सूत्रकर्तार कथमिति तत्र जयंत भट्टेन संक्षेप विस्तर धिया तान तान कर्तृन् आचक्षते समन्वयवन्ति अस्माकमत्र गवेषणाधारा कीदृशी वर्तते। एव प्रथमा गवेषणाधारा जयंत भट्टेन प्रतिपादिता। सूत्रं यज्जातं तत्तु गवेषणात्मकं गवेषणा प्रसूतम किम संक्षेप विस्तर धिया तान तान कर्तृन् आचक्षते इति। प्रमाणैरर्थ परीक्षणं न्यायः नाम सर्व प्रमाण मूलक प्रतिज्ञादीना पंचावयवेन अर्थस्य परीक्षा। मान्याः न्यायशास्त्रे यद् अनुमानम् उच्यते तत्तु द्विविधं भवति, स्वार्थानुमानं परार्थानुमानं। परार्थानुमाने परान् बोधयितुं 5 अवयवाः सन्ति। प्रतिज्ञा हेतु उदाहरणम् उपनयः निगमनमिति। मया किमुच्यते को न्यायः? प्रमाणैरर्थ परीक्षणं न्याय इति भाष्यकार वदति। सर्व प्रमाण मूलक प्रतिज्ञादि न पंचसंख्याकावयवेन अर्थस्य परीक्षा एव। अत्र जे 5 अवयवाः सन्ति प्रतिज्ञा हेतु उदाहरण उपनय निगमनमिति। तत्र प्रतिज्ञा पदेन आगम प्रमाणं शब्द प्रमाणम् आगच्छति, हेतु पदेन अनुमानम् आगच्छति,
उदाहरण पदेन प्रत्यक्ष प्रमाण, उपनय पदेन उपनय प्रमाण। नैयायिकाः चतुर्विधं प्रमाणं स्वीकुर्वन्ति, प्रत्यक्षानुमानोपमान शब्दात् प्रमाणानि। अतएव अत्र सर्वेषां प्रमाणानाम् आधार रूपेण पंच अवयवाः विद्यन्ते। अत्रैव गवेषणाधारा प्रसूता। कस्यापि वस्तुनः सिद्ध्यर्थम् अनुमानेन पंच सोपानानि निर्दिष्टानि। प्रथमतः शब्देन भवति वक्तव्यम्, भवता साधयितुम् इष्यते। पर्वतः वह्निमान् धूमात्, पर्वते वह्नि न दृश्यते, अतएव वह्नि वर्तते इति पर्वत वह्निमान् इति मदीया प्रतिज्ञा। तत्र हेतु दीयते, अनुसंधानं भवति, तत्र हेतुः साधनम् आवश्यकम्। सत्यप्रतिष्ठा गवेषणायाः मूलमन्त्र। तत्र उदाहरणं दत्तं। यथा चुल्याम् अस्माकम् अग्नि वर्तते, धूमोऽपि वर्तते, पर्वते धूम वर्तते, वह्निमान् धूमात्। अतएव धूमलिङ्गकेन पर्वते वह्नि अस्माभिः साध्यते। उदाहरणं दीयते तत्र हेतुना। पर्वतो वह्निमान् धूमात् इत्यत्र पर्वतो वह्निमान् धूमात् इति प्रतिज्ञा। तत्र हेतुपदेन धूम इति गृह्यते। सदेतुद्वारा अस्माकं वह्नि साधनं भवति। अत्र तत्र उदाहरणं यद् भवति तत्तु प्रत्यक्षं। कुत्र? चुल्यामेव। चुल्याम् अस्माकं धूम वर्तते, वह्निरपि वर्तते। यद् उदाहरणं भवति तत्तु वस्तुतः लौकिकपरीक्षयो बुद्धिसाम्यं भवति। उपनयं यदा उपनयपदेन अस्माभिः उपमानं प्रमाणम् अङ्गीक्रियते। अत्र गवेषणाधारा निगमनं तत्र निर्यास गवेषणाय। एवमेव प्राचीना गवेषणाधारा तत्र स्पष्टा। अतएव प्रत्यक्षागम अनुमानम् अन्निख्या तया प्रवर्तते न्यायशास्त्रं न्यायविद्या। अतएव जद अनुमानं तावत् प्रत्यक्षस्य विरोधी भवति, आगमस्य विरोधी भवति, तत्तावत् अनुमानम् अनुमानपदवाच्यं न भवति, न वा तत् न्यायशास्त्रपदवाच्यतां गृह्णाति। उदाहरणमेकं दास्यामि। प्रत्यक्षरूपेण यथा यदि केनापि उच्यते अग्निः अनुष्णः कर्जत्वात् जलवत्। अस्माकं वह्निः अनुष्णः, वह्नौ उष्णता नास्ति। यतः वह्निः अस्माभिः उत्पाद्यते कर्जत्वात् जलवत् इति। तत्तु अनुमानं न भवति, न्यायाभास इति। न्यायाभास नाम आभास नाम दोषः। वस्तुतः न्यायवत् आभासते। अतएव दोषदुष्टमिदम् अनुमानम्। इदं तात्विकं न भवति। यतः त्वगिन्द्रेण अस्माभिः वह्ने उष्णता ज्ञाता एव, ज्ञायते च। अतएव इदम् अनुमानं दोषग्रस्तम्। तदनन्तरं यदि आगमविरुद्धम् अनुमानं नरशिरः कपालं शुचि प्राण्यंगत्वात् शंखवत्। यथा अस्माकं वेदे शंखस्य शुद्धता परिकीर्तिता, तथैव शंखस्तावत् प्राणिविशेषस्य अंगरूप। अतएव नरकपालम् अपि नरशिरकपालम् अपि अस्माकं शुद्धं स्यात्। प्राणिनः अंगविशेषात् इदं वेदे अशुद्धं भवति इति कृत्वा यद् अनुमानं तावत् प्रत्यक्षस्य विरोधं करोति तथा आगमस्य विरोधं करोति, स एव न्यायाभासः इति अस्माकं भाष्यायनेन उक्तम्। मन्याः इदानीं भवन्तः पश्यन्तु, न्यायशास्त्रस्य बहुविधं नामं वर्तते।
बहुविधं नाम वर्तते। मया उक्तम् अन्वीक्षा, परीक्षा, अन्वेषणम्, अन्वीक्षिकी, तर्कविद्या, प्रमाणविद्या इति। यतः प्रथमतः लक्षणं भवन्तः पश्यन्तु, प्रमाणैरर्थपरीक्षणं न्यायः, प्रमाणैरर्थपरीक्षणं न्यायः। अतएव बिना प्रमाणं वस्तुनः सिद्धिर्न भवति। न हि कश्चित् विपश्चित् केवलं वचनश्रवणेन तावत् सत्यतां गृह्णाति, तत्र प्रमाणम् आवश्यकम्। अतएव न्यायशास्त्रं प्रमाणशास्त्रं। नीयते विवक्षितार्थ सिद्धि अनेन इति न्यायः। इदानीं मन्याः आदिसर्गादिव न्यायविद्या प्रवृत्ता, सर्वापि विद्या आदिसर्गात् प्रवृत्ता, किन्तु गवेषणा दृष्ट्या कुत्रचित् संक्षेप विस्तरद्या आलोचना प्रसंगात् अस्माकं मुखं समुपस्थिता। विद्या चतुष्टयी भवति इति प्राचीना, तत्र दण्डनीति, वार्ता, अन्वीक्षिकी त्रयी पदेन अस्माकं वेदो ग्राह्यः। तत्र वेदे मन्या इदानीम् एकं कारणं वच्मि। शास्त्रभेदः कथं? प्रस्थानभेदात्। किं नाम प्रस्थानम्? असाधारण प्रतिपाद्य एव प्रस्थान शब्देन अस्माभिः बोध्यते। न्याय वैशेषिकयो समानतन्त्रता इति सत्यम्। सर्वज्ञानमयो वेदः, सर्वं तत्त्वं वेदे निहितम्। तर्हि अन्यत् शास्त्रं किमर्थकं भो? प्रस्थानभेदात्। यथा त्रयीति मया उच्यते, तत्र अग्निहोत्र होमादि तावत् प्रस्थानं भवति। वार्ता नाम कृषिवाणिज्य कृष्यादि शास्त्रं, तत्र हलसकटादि तावत् प्रस्थानं। तदनन्तरं दण्डनीति इति उच्यते, तत्र अमात्य राजामात्य आदि तावत् प्रस्थानं। तदेव न्यायशास्त्रं स्वतन्त्रं कथं? प्रस्थानभेदात्। महर्षिणा गौतमेन न्यायस्य प्रथमाध्याये प्रथमान्निके प्रथमसूत्रे 16 पदार्थाः उक्ताः। ते च पदार्थाः प्रमाणादारभ्य निग्रहस्थानन्ताः 16 विधाः। सर्वेपि पदार्थाः प्रमाणे प्रायः प्रमेय अंतर्भुक्ताः, किन्तु प्रमाण प्रमेय संशय प्रयोजन दृष्टान्तादि जे पदार्था, तत्र संशयादारभ्य निग्रहस्थानन्ता जे 14 पदार्थाः भवन्ति, ते तावत् न्यायशास्त्रस्य पृथक् प्रस्थानः। कथनस्य अयम् अभिप्रायः, सर्वासाम् उपनिषदाम् आत्मजाथात्म्य प्रतिपादनेनैव चरितार्थत्वम्। न्यायशास्त्रं यदि केवलम् आत्मतत्त्वस्य विचारे प्रवृत्तं स्यात्, तर्हि अध्यात्म विद्या मात्रं स्यात्। किन्तु अत्र संशयादयः जे पदार्थाः पृथग्भूताः, ते तावत् प्रस्थानरूपाः भवन्ति। अतएव न्यायशास्त्रं केवलम् आत्मतत्त्वं न विचारयति, तदतिरिक्तमपि वस्तु विचारयति इति कृत्वा एकेन वाक्येन अस्माभिः वक्तुं शक्यते, किं प्रयोजनं न निर्णीते नानुपलब्धे न्यायः प्रवर्तते किन्तु संशयिते अर्थे। इदानीं बुद्धेश्वर षडङ्गी महोदयः मया उच्यन्ते गवेषणाय आधारः अत्र द्रष्टव्यः।
जत्र एक पक्ष वदति अत्र तावत् वह्नि नास्ति, अपर पक्ष वदति अत्र वह्नि वर्तते, अतएव संशयस्य किं स्वरूपम संशयिते अर्थेव न्याय प्रवर्तते। अतएव न्याय शास्त्रम विना गवेषणाधारा कदाचित न संभवति। मन्याः न्यायशास्त्रस्य प्रशंसा अस्माभिः श्रुता। भवन्तः सर्वे जानन्ति काणादं पाणिनीयं च सर्वशास्त्रोपकारकम्। काणादम् इत्यत्र कणादपदेन उपलक्षणम्। काणादपदेन उपलक्षणम् नाम वैशेषिकदर्शनं न्यायदर्शनं च। न्यायदर्शनं न्यायशास्त्रं प्रमाणशास्त्रम्, पाणिनीयं च तावत् पदशास्त्रम्, मीमांसाशास्त्रं वेदवाक्यार्थविद्या इति। अतएव पदविचार, प्रमाणविचार, वाक्यार्थविचार इति विचारः आवश्यकाः भवन्ति। गवेषणाक्षेत्रेपि एतेषां महत्त्वम् अवश्यमेव वर्तते। तत्र किमुच्यते? मोहं ऋणद्धि विमलीकुरुते च बुद्धिं, सूते च संस्कृतपद व्यवहार शक्तिं, शास्त्रान्तराभ्यसन योग्यतया जुनक्ति, तर्कश्रमो न तनुते किमिहोपकारम् इति विश्वगुणादर्श चंपू ग्रंथे स्पष्टतया उच्यते। तत्र यः रचयिता भवति स महाकवि श्रीमद् वेंकटाध्वरी। स किं वदति न्यायशास्त्रस्य प्रशंसायां? मोहं ऋणद्धि विमलीकुरुते च बुद्धि। मोह नाम तावत् बुद्धिभ्रम। न्यायशास्त्र द्वारा अस्माकं भ्रमज्ञानस्य निवारणं भवति। चक्षुषा अस्माभिः दृश्यते, तत्र शुक्तिकायां यत् रजतज्ञानं भवति तत्तु कथं भवति? शुक्तिकायां रजतज्ञानं, रज्जौ सर्पज्ञानं, मिथ्याज्ञानं तत्र कुत्र वर्तते? भवन्तः पश्यन्तु न्यायशास्त्रदृष्ट्या। ज्ञानस्य अध्यास भवति, आरोप भवति। कथं? सादृश्यवशात्। सुक्तिकायां यद् रजतज्ञानं भवति, सुक्तिकायां चाकचक्यं वर्तते, रजतेपि चाकचक्यं वर्तते। पुरोवर्ति वस्तु सुक्तिका वर्तते, तत्र कश्चन धर्म वर्तते, स तावत् धर्म सुक्तिकात्व धर्म, रजते रजतत्व धर्म। किंतु यदा सुक्तिकायां रजतत्व प्रकारक ज्ञानम् अस्माकं भवति तदेव मिथ्याज्ञानम्। मिथ्याज्ञानं कस्मिन् अंशे वर्तते? धर्मांशे मिथ्याज्ञानं भवति, न तु धर्म्यंशे। पुरोवर्ति वस्तु तावत् सुक्तिका, तत्तु सत्यरूपा। किंतु तत्र रजतत्व ज्ञानं भ्रमरूपं भवति। अतएव मोहं ऋणद्धि विमलीकुरुते च बुद्धिम्। अस्माकं बुद्धेः नैर्मल्यं न्यायशास्त्रद्वारा भवति। सूते च संस्कृतपद व्यवहार शक्ति। संस्कृतानि जानि पदानि, संस्कृतानि नाम प्रौढ़त्व परिशुद्धत्वादि संस्कारयुक्तानि जानि पदानि, तेषां व्यवहारे नाम भाषणे शक्तिं सामर्थ्यं सूते जनयति तर्कश्रमः। तर्कश्रम नाम तर्कशास्त्रे श्रमः अभ्यासः दस्य श्रमः। पुनश्च किं करोति? शास्त्रान्तराभ्यसन योग्यतया जुनक्ति। शास्त्रान्तरम् अन्य शास्त्रं शास्त्रान्तरम्। व्याकरणाद्यन्य शास्त्रस्य तावत् अभ्यसने योग्यतया जुनक्ति। अतएव तर्कश्रम यह संसारे किं न करोति?
भवन्त विचारयन्तु। पुनश्च न्यायभाष्यकारेणापि उच्यते प्रदीपः सर्वविद्यानाम् उपायः सर्वकर्मणाम् आश्रयः सर्वधर्माणाम् विद्युद्देशे प्रकीर्तिता। शास्त्रम् सर्वविद्यानां तावत् प्रकाशकं भवति। प्रदीपस्वरूपं न्यायशास्त्रम्। यथा अन्धकारस्य दूरीकरणं प्रदीपद्वारा भवति, यदा अन्धकारस्य दूरीकरणं जातं तदा तत्र विद्यमाना सर्वेऽपि पदार्थाः अस्माकं प्रत्यक्षतां गृह्णाति एव। सर्वेऽपि पदार्थाः प्रत्यक्षताम् आगच्छन्ति, प्रत्यक्षतां प्राप्नुवन्ति इत्यर्थः। तर्हि न्यायशास्त्रं प्रकाश स्वरूपम् उपायः सर्वकर्मणां। तत्र कर्मपदेन यत्किमपि कर्म भवतु, लौकिकं भवतु अलौकिकं, तत्रयम् उपायः भवति न्यायशास्त्रम्। आश्रयः सर्वधर्माणाम्, अत्र आश्रयपदेन रक्षक इति। सर्वधर्माणां पदार्थत्वधर्म भवतु अथवा अलौकिक कश्चन धर्म भवतु, तस्य आश्रय भवति अस्माकं न्यायशास्त्रम्। अतएव प्रदीपः सर्वविद्यानाम् उपायः सर्वकर्मणाम् आश्रयः सर्वधर्माणां विद्युद्देशे प्रकीर्तिता। वेद प्रामाण्य रक्षा न्यायशास्त्र द्वारा। वेदे प्रतिपादितं यत् तत्त्वं तत्र यदि कदाचित् विवादो जायते सज्जुक्तिभिः न्यायशास्त्रं तत्र प्रमाणतां तावत् रक्षति। अतएव मान्या भवन्त जानन्ति इदं न्यायशास्त्रं यद् मया उच्यते तद्विधा विभक्तम् एकं प्राचीनन्यायनाम्ना अपरं तावत् नव्यन्यायनाम्ना। नव्यन्याय तावत् पारिभाषिक भाषा बहुलः। पारिभाषिक भाषां गृहीत्वा न केवलं न्यायशास्त्रं किं बहुना साहित्यकारेण रसंगाधरकारेणापि नव्यन्यायस्य भाषा तावत् प्रयुक्ता। अन्यथा शास्त्रार्थं काचित् एका भाषा विशिष्टा भाषा आवश्यका, वैज्ञानिकी भाषा, सा भाषा न्याय भाषा एव। प्रमाणशास्त्र रूपा भाषा। तत्र लक्षण प्रमाणाभ्यां वस्तु सिद्धि अस्माभिः उच्यते। कस्यापि वस्तुना सिद्धि यदा भवति लक्षण प्रमाणाभ्यां भवति। न्यायस्य परिभाषा कथं तावत् भवन्तः जानन्ति ज्ञानं विषयं गृह्णाति, किन्तु केन रूपेण गृह्णाति भो? एकम् उदाहरणं दास्यामि भवतां समेषां। भवन्तस्तु तत्र जानन्ति एव, तथापि ये अधीयानाः अन्तेवासिनः भवन्ति तेषां कृते वच्मि, यदि अत्र ते श्रोतुकामाः भवन्ति। बह्नीति मया उक्तम्। तत्र बह्नौ तेजस्त्वधर्म वर्तते। बह्नी एक विषयः, विषये विद्यमान धर्मः विषयता। तर्हि बह्नौ एका विषयता वर्तते। नव्यन्याय भाषा मद्दृष्ट्या वस्तुतः श्रद्धाभाजां कृते सरला भवति, न कठिना। एकवारं न्यायभाषां ज जानाति श्रद्धा भवति वा, तत्र चमत्कारिता काचित् भिन्ना भवति वस्तुनः स्वरूपसिद्धये। तर्हि बह्नी एक विषयः, तर्हि विषये एक धर्म वर्तते, सा तावत् विषयता नाम्ना परिचिता। तर्हि बह्निनिष्ठा विषयता। बह्नी तावत् तेज पदार्थ, अतएव बह्नौ तेजस्त्वं वर्तते। तेजस्त्वं धर्मः बह्नौ वर्तते। बह्निस्तावत् द्रव्यं, द्रव्यरूपः, द्रव्यत्व धर्म अपि बह्नौ वर्तते। पुनश्च बह्नौ तावत् बह्नित्व धर्म वर्तते। अतएव
अधुना ज्ञानं बह्निं केन रूपेण गृह्णाति? बह्निनिष्ठा विषयता केन रूपेण अस्माकं ज्ञानपथे भासते? यदि केनादुच्यते तेजस्त्वधर्मेण तर्हि तेजस्त्वं तावत् सूर्येऽपि वर्तते, तत्तु न भवितुमर्हति। यदि द्रव्यत्वरूपेण स्यात् तर्हि जलेऽपि तद्वर्तते। अतएव बह्नौ कश्चन असाधारण धर्म वर्तते, स एव असाधारण धर्म बह्नित्वरूपः। अतएव बह्निनिष्ठा विषयता बह्नित्व धर्मावच्छिन्ना। अतएव ज्ञानं बह्नित्व धर्मेण बह्निं तावत् गृह्णाति। अतएव यदा अस्माभिः उच्यते बह्नि ज्ञानं तदा किं भवति? तत्र विषयत्रयं भवन्तः पश्यन्तु। बह्नौ च धर्म वर्तते बह्नित्व धर्मः, स तावत् प्रकारतया उच्यते। बह्निस्तावत् ज विषय एक विषय बह्नि अत्र धर्मी रूपेण वर्तते। अतएव धर्मिता विषयता बह्नौ वर्तते विशेष्य रूपा वा। बह्नौ बह्नित्वं समवाय संबंधेन वर्तते, तर्हि अत्र विशेष्यता प्रकारता तथा संसर्गता वर्तते। बह्नौ विशेष्यता बह्नित्वे प्रकारता संसर्गे नाम समवाये संसर्गता वर्तते। यदा कश्चन नैयायिक वक्ति बह्नि ज्ञानमिति तदा स किं वक्ति? बह्नित्व प्रकारक समवाय संसर्गक बह्नि विशेष्यक ज्ञानम्। अनेनैव रूपेण यदि विचार स्यात् संदेहस्य लेशतोऽपि अवकाशः न स्यात्। लक्षण प्रमाणाभ्यां वस्तु सिद्धि। मन्यः व्यावर्तकं विशेषणं भवति, विशेषणं वस्तुतः लक्षणं भवति। लक्षणं नाम असाधारण धर्मः, लक्ष्यस्य यः असाधारण धर्मः तदेव लक्षणं भवति, तदेव लक्षणं भवति। अतएव असाधारण धर्म द्वारा वस्तुनः अन्य पदार्थेभ्यः पृथक् सत्ता अस्माभिः अंगीक्रियते। यथा तत्र उच्यते किं लक्षणस्य किं लक्षणं न जह धर्मः लक्ष्ये व्याप्य वर्तते अन्यत्र कुत्रापि न वर्तते स एव धर्मः लक्षणस्य लक्षणमिति। बह्नित्व धर्म बह्नौ केवलं वर्तते समवाय संबंधेन, अन्यत्र कुत्रापि नास्ति। बह्नि एक पदार्थः तत्र पदार्थत्वं वर्तते, बह्नि कार्यः कार्यत्व धर्म वर्तते, बह्नि द्रव्य रूप तत्र द्रव्यत्व धर्म वर्तते। एते सर्वे धर्माः द्रव्यत्व पदार्थत्व रूपाः एते साधारण धर्माः भवन्ति। साधर्मेण वस्तुना परिचिति पृथक्तया अन्यस्मात् न भवितुमर्हति, वैधर्मेण भवति। अतएव विशेषणं व्यावर्तकं भवति। व्यावर्तकं यद् भवति तद् अवच्छेदकं भवति। व्यावर्तकम् अवच्छेदकम्, अवच्छिन्नं यद् भवति तद् विशिष्टं भवति। अर्थात् बह्नित्ववान् बह्नि अथवा बह्नित्व विशिष्टं बह्नि इति अस्माभिः उच्यते। अधिकं न वच्मि। लक्षणेन लक्ष्यं ज्ञाप्यते न तु क्रियते। यदा गोशब्दस्य लक्षणम् अस्माभिः क्रियते गोप्राणि तत्र गोत्वमेव भवति। नव्यन्यायभाषया किं भवति? प्रकृत लक्ष्यता वच्छेदक
धर्म समन्यतः असाधारण धर्म अत्र काठिन्यं किमपि नास्ति छात्राणां कृते वच्मि प्रकृत धर्म इति भवति किमपि उच्यते न वस्तुतः प्रकृत लक्ष्यता अवच्छेदकं नाम अस्माकं लक्ष्यागौ लक्ष्यता गविवर्तते लक्ष्यतायाः जः धर्म स एव असाधारण धर्म स एव अवच्छेदक रूपः कः धर्मः शृङ्गित्वं वा तर्हि महिषादौ अतिव्याप्ति तत्तु असाधारण धर्म न भवति कृष्णत्वं वा तत्तु न भवितुमर्हति यत्र कृष्णत्वं नास्ति गवि तर्हि सा तावत् गौ न भवति वा तर्हि असाधारण धर्म रूपेण तत्र यद् वर्तते शास्त्रादिमत्वं गलकम्बळत्वम् इति उच्यते इति कृत्वा प्रकृतपदं दत्तम् अस्माभिः यद्वा भवतु इति नव्यन्यायस्य चर्चा मया केवलं सामान्यतया कृता प्राचीनन्याये 16 पदार्थाः उक्ता इदानीं प्रश्नः मान्या एते जे 16 पदार्थाः एतान् विहाय पदार्थान् विहाय अपरे पदार्थाः न सन्ति वा सन्ति तर्हि 16 पदार्थाः इति भवद्भिः कथम् उच्यन्ते मुक्ते उपयोगिनः एते 16 पदार्थाः अन्यथा पदार्थाः इति नैयायिकानां मतम् तत्र मुक्ते उपयोगिनः जे 16 पदार्थाः एतेषु पदार्थेषु केचन तावत् पदार्थाः साक्षात् केचन तावत् परम्परायाः मुक्तेः उपकारकाः भवन्ति न्यायस्य प्रथम पदार्थ भवति प्रमाणम् अतएव न्यायशास्त्रं प्रमाणशास्त्रं प्राधान्येन व्यपदेशाः भवन्ति इति न्यायेन भवन्तः पश्यन्तु नव्यन्याये 7 पदार्थाः यथा वैशेषिके युक्ताः यथा द्रव्यगुणकर्म सामान्य विशेष समवायाभावः 7 पदार्थाः तत्र प्राचीनानां विरोधः नास्ति यत् प्रमाणम् अस्माभिः उच्यते तत्र प्रमाकरणं प्रमाणम् इति उच्यते का नाम प्रमा यथार्थानुभव प्रमा यथार्थपददानेन अयथार्थानाम् अग्राहकता यथार्थपदेन यथा अर्थ इति यथार्थ इति न तथा संशयस्यापि यथार्थत्वं स्यात् तर्हि किम् अयथार्थानाम् अग्राहकता अयथार्थ ज्ञानानि के भवन्ति तर्क संशय विपर्यय ज्ञानानि निरस्यन्ते यथार्थ अनुभव पदेन स्मृते निरासः अतएव प्रमाकरणं प्रमाणम् अर्थात करणं नाम जनकम् जेन प्रमाणं जेन प्रमा जन्यते तदेव प्रमाणं वैयाकरणा वदन्ति साधकतमं करणम् अतिशयने तमविष्टनो इति सूत्रम् अतिशय अर्थे तम प्रत्यय भवति तर्हि रामकुठारेण काष्ठं छिनत्ति अत्र कुठारस्यैव करणत्वसंज्ञा अस्माभिः आकर्णिता दृष्टा च कारणानि बहुनि सन्ति तत्र असाधारणत्वम् असाधारण न्यायशास्त्रे व्यापारवत् असाधारणं कारणं करणम् अथवा असाधारणं कारणं करणं फलादविवच्छिन्नं कारणं करणम् इति बहु मतान्तरं वर्तते प्राचीनानां नवीनानां तर्हि लक्षण प्रमाणाभ्यां वस्तुसिद्धि प्रमाणशास्त्रं न्यायशास्त्रं भवति प्राचीनन्याये 16 पदार्थाः अन्तिमं लक्ष्यम् अस्माकम् अपवर्गः इदानीं गवेषणाधारा न्यायशास्त्र पदार्थेषु भवन्तः पश्यन्तु परार्थानुमाने जे 5 अवयवाः सन्ति तत्र 5 सोपानानि सन्ति एव गवेषणाक्षेत्रे हेत्वाभासचर्चा वर्तते हेतुवदाभासते इति हेत्वाभासा इदानीं भारतवर्षे जा अवस्था भवद्भिः सर्वैः आकर्णिता अनुभवपथे अस्माभिः सा अवस्था नीयते वचसा न उच्यते तत्र किं कारणं भवति हेत्वाभास एव कारणं भवति हेतु
हेतुवदाभासन्ते इति हेत्वाभासा, असदहेतवः हेतुवदाभासन्ते, हेतुलक्षण रहिता हेतवः हेतुव आभासन्ते सादृश्यवसा। अतएव धर्मेषु विप्लवः, गवेषणा क्षेत्रे भी विप्लव स्यात् यदि हेत्वाभासस्य निरूपणम् अस्माभिः न क्रियते। न्यायशास्त्रे वाद जल्प वितण्डा छल इत्यादीनां वर्तते। तिस्र कथा छलवादिनो ये सन्ति ते अर्थान्तरं नीत्वा तावत् प्रकृतं तत्त्वं गोपयन्ति। तत्त्वं नाम किं भो? अनारोपितं रूपं। गवेषणा किं भवति? गवेषणाया अनारोपितं रूपम् अस्माभिः प्राप्यते। यदारोपितं रूपं तद् भ्रमात्मकं भवति। सत्यस्य प्रति सत्यं तावत् अनारोपितं रूपं, तत्तु न्यायशास्त्रद्वारा भवति। अतएव सर्वेषां शास्त्राणां यथा उपयोगिता वर्तते, न्यायवासनया मया उच्यते न्यायस्य तावत् तत्र अपरिहार्यता अवश्यं भाविनी। नवकम्बलोऽयं माणवकः, नव यदि कश्चन वदति वाक्छलम् उपचारछलं सामान्यछलम्, कश्चन मानवक नूतनं कम्बलं धारयति। यदि कश्चन वदति नवकम्बलोऽयं माणवकः, अपर वदति कै नै नवो नवकम्बलानि नाम नवसंख्या संख्याक कम्बल विशेषा अत्र न वर्तन्ते। अतएव नायं नवकम्बलवान्। तर्हि छलस्य ज्ञानमपि आवश्यकम्। तत्त्वज्ञान सिद्धौ जल्पवितण्डयोऽपि अस्माकम् आवश्यकता वर्तते, अन्यथा गुरूणां रक्षा न भवेत्, सत्यस्य अवलोपो भवेत्। अतएव न्यायशास्त्रे बहुधा गवेषणा जाता। अयं मम अनुभवः। नव्यन्यायस्य या भाषा वर्तते, प्रथमतया तद्विदः जे भवन्ति इदानीम् अनुसरन्ति सरलया गिरा कथं तावत् तत्र अर्थबोधजनानां भवेत्, तदर्थं चेष्टा इदानीं प्रचलति। तया चेष्टया अस्माकं को लाभः भवेत्? गवेषणायाः द्वारं सर्वेषां कृते उन्मुक्तं भवेत्। न्यायशास्त्रस्य या भाषा वर्तते, वैज्ञानिकी भाषा नाम पारिभाषिकशब्दाः, तेषां प्रयोगस्थलं किं भवति, तेन शास्त्रस्य पदपदार्थज्ञानं कथं जायते, तेन गवेषणा अस्माकं तावत् सुलभतया अग्रे गच्छति। नास्त्यत्र सन्देहस्य लेशतोऽवकाशः इति ममानुभवः। प्राचीन परंपरा अस्माकं वर्तते, तस्यां परंपरायां यद् गूढं तत्त्वं वर्तते तत् सरलया गिरा लोकपथम् आगच्छतु, तेन समेषाम् उपकारः भवेत्। हेत्वाभासस्य चर्चा, अरे मुक्तेः ज्ञानं तावत् तत्त्वज्ञानं भवति, हेत्वाभास किं करिष्यति? असधेतुं विना निर्दुष्टम् अनुमानं न भवति, ज्ञानं न भवति। कः सधेतु, को वा असधेतु? अतएव जे तावत् अस्माकं विपरीत ज्ञानवादिनः सन्ति, ते तावत् किं वदिष्यन्ति? प्रतिपक्षाः भवन्ति। ते तावत् असधेतुं गृहीत्वा अस्माकं ज्ञानं दूषितं करिष्यन्ति। तदनन्तरं तत्त्वज्ञानात् निःश्रेयसाधिकम्। तत्र वैशेषिकदर्शनस्य योगदानम् अवश्यं वर्तते। योग प्राणायाम इत्यादयः न्यायशास्त्रेऽपि भूरिशः अङ्गीकृता एते पदार्थाः। वस्तुतः अन्यः पश्यन्तु, पदार्थाः नाम के? प्रमितिविषयाः पदार्थाः। यथार्थज्ञानस्य ये विषयाः भवन्ति ते पदार्थाः भवन्ति। अतएव न्यायशास्त्रं प्रमाणशास्त्रं तत्प्रमाणं प्रत्यक्षम् अनुमानम् उपमानं शाब्द इति। प्रमाकरणं प्रमाणं न्यायशास्त्रे प्रमा चतुर्विधा भवति, अतएव प्रमाणम् अपि चतुर्विधं भवति। तत्र न्यायसूत्रे यत् प्रमाणलक्षणं प्रत्यक्षम् इन्द्रियार्थसन्निकषोत्पन्नम् इत्यादि, तत्तु जन्य प्रत्यक्षं भवति।
यदि एकेनैव वाक्येन ईश्वरस्य नाम परमात्मनः जीवस्य प्रत्यक्ष लक्षणम् अस्माकं वक्तव्यं स्यात् तर्हि ज्ञानाकरणकं ज्ञानम्। ईश्वरस्य ज्ञानं न जायते, जन्य ज्ञानं नास्ति, ईश्वर नित्य ज्ञानम् अपि नित्यम्। अतएव न नित्यस्य करणायोगात् मानवानां ज्ञानम् अनित्यं तत्तु चतुर्विधं प्रत्यक्षात्मकं भवितुमर्हति, अनुमानात्मकं प्रत्यक्षात्मकं प्रत्यक्षं प्रमातावत् प्रत्यक्षात्मिका अनुमानात्मिका तथा उपमानात्मिका प्रत्यक्षम अनुमिति उपमिति तथा शाब्द एकस्य वाक्यस्य श्रवणेन व्याकरण शास्त्रे पदम नाम सुप्त्यन्तं पदम, न्याय शास्त्रे सक्तं पदम। तर्हि उभय ज्ञानं यदि न स्यात् तर्हि शास्त्रान्तरभ्यसने अस्माकं योग्यता कुतः तावत् प्रतिभाषेत। अंतिम पर्याये जगन्नाथं स्मरामि, वस्तुतः मुक्तिरेव अस्माकम् उद्देश्यभूता। संसारे जीवन धारणार्थं संसादय पदार्थाः उपयुज्यन्ते, सर्वत्र शुद्धता आवश्यका। कर्मवादेन अस्माकं चित्त संशुद्धि, तदनन्तरं तत्त्वज्ञानोदय, तत्त्वज्ञानात् निःश्रेयसाधिगम। अतएव किमुच्यते? प्रमाण प्रमेय संशय प्रयोजन दृष्टान्त अवयव सिद्धांत अवयव तर्क निर्णय वाद जल्प वितंडा हेत्वाभास छलजाति निग्रह स्थानानां तत्त्वज्ञानात् निःश्रेयसाधिगम। निःश्रेयस्य अधिगमः कर्मणि षष्ठीति। वस्तुतः इदं मम अनुभव पथे वर्तते। काणादं पाणिनियं च सर्वशास्त्रोपकारक। अधिकं न वच्मि, भवन्तः सर्वे जानन्ति। अहं तावत् व्याख्यानार्थं नागतः, किन्तु भवान् तत्र सूचयितुं स्मारयितुम् आगतः। समेषां मङ्गलं कामये। अत्र ये आचार्याः सन्ति सत्पथि महोदयाः, मदीया अग्रजाः ये भवन्ति प्रमोदरञ्जन मिश्र महोदया, प्रमोद मिश्र महोदयाः, अपरे येऽपि गुरवः सन्ति, प्रणम्याः तेषां कृते मदीया प्रणति। कनिष्ठेभ्यः तावत् साधुवाद शुभेच्छा, कनिष्ठानां कृते शुभेच्छा। अत्र मदर्थं सुयोगं दत्तवद्भ्यः अस्माकं बुद्धेश्वर षडङ्गी महोदयेभ्यः तत्र संख्यातीता शुभेच्छा। समेषां मंगलं कामे। अनेन कर्म विधिना वस्तुतः न केवलं संस्कृत जगतः समग्रस्यापि विद्या जगतः समुन्नति, गवेषणा मार्गस्य समुन्नति अवश्यं भाविनी, नास्त्यत्र संदेहस्य लेशतोऽवकाश। अंतिम पर्याये समेषां मंगलं कामयमान अनाथनाथस्य नीलकंदर निवासिन जगन्नाथस्य चरणारविंद जुगले समेषां मंगलं कामयमान मदीयं वचनम् उपसंहरामि। जयतु संस्कृतं, जयतु गवेषणाधारा, जयतु इयं संस्था इति। नमो नमः। वयं धन्याः कृतकृत्याः आचार्याः। भवन्तः न्यायशास्त्रं सर्वे छात्राः न्यायम् इति न्यायनाम श्रुत्वा सर्वे भयं कुर्वन्ति। यथा भवन्तः अत्र न्यायशास्त्रस्य विषयं सरल उपायेन उपस्थापितवन्तः, मन्ये अत्र अस्माकं समेषां महान् उपकारः भविष्यति इत्यत्र नास्ति संदेहस्य लेशः। यथा भवन्तः उक्तवन्तः धर्मार्थ काम मोक्ष, धर्म अर्थ काम मोक्षः भवति पुरुषार्थ चतुष्टयः। तत्र मार्गद्वयं, तत्र दृष्टमार्गः अदृष्टमार्गः। यथा भवन्तः उक्तवन्तः जो मलिनः भवति स स्वयमेव स्नातुं गच्छति। अदृष्टमार्गं तु अदृष्टमार्गः स्वर्गादयः। अदृष्ट दर्शनार्थं शास्त्रम् अस्माकं भवति चक्षुः। तत्र अज्ञाः
संदिग्धाः विपर्यस्ताः निश्चिताः इति भेदेन चत्वार पुरुषाः सन्ति अस्माकं समाजे इति भवन्तः उक्तवन्तः। पुनः तत्र दर्शन शब्दस्य व्युत्पत्ति विषये तत्र दृश् धातोः करणे ल्युट् दृश् धातोः भावे ल्युट् प्रत्ययेन कथं दर्शन शब्दस्य निष्पत्तिः भवति भवन्तः उक्तवन्तः। करणार्थके शास्त्रपदवाच्यं दृश्यते ज्ञायते परमतत्त्वम् अनेन इति दर्शनम्। तत्र पुनः दर्शनं कथम् आस्तिकं नास्तिकं भेदेन द्विधा भवति अस्मिन् विषये भवन्तः आलोचितवन्तः। वेद प्रामाण्यं न स्वीकुर्वन्ति जे ते भवन्ति नास्तिकाः। आस्तिकं पुनः षड्विधं तत्र पुनश्च नास्तिकमपि प्रकारान्तरेण षड्विधं यतोहि बौद्धदर्शनस्य चत्वारः भेदाः आहत्य तत्र नास्तिकदर्शनानि षड्विधानि भवन्ति। वस्तुतः त्रीणि नास्तिकदर्शनानि, अतः षड्विधं नास्तिकदर्शनं। पुनश्च आत्मा वा अरे द्रष्टव्य श्रोतव्य मंतव्य निदिध्यासितव्यः तत्र बृहदारण्यक उपनिषदः वाक्यम् अत्र भवन्तः उपस्थापितवन्तः। आत्मसाक्षात्कारः मोक्षः। तत्र उपासना भवति त्रिविधा, तत्र श्रवणं मननं निदिध्यासनम् एवं प्रकारेण उपासना त्रिविधा सन्ति भवन्तः उक्तवन्तः। आत्मविषये श्रवणं कर्तव्यम्। द्वितीय उपासना भवति मननम् अनुचिन्तनम्। अच्छा, यथार्थ अनुचिन्तनं भवति निदिध्यासनम्। अनु नाम पश्चात्, मानं नाम ज्ञानं भवति अनुमानम्। प्रत्यक्ष अनुमानं प्रत्यक्षागमाश्रितं भवति अनुमानम्। यद् अनुमानं प्रत्यक्षस्य विरोधी न भवति तदेव भवति शुद्धम् अनुमानम्। अनुमानस्य तत्र नामान्तराणि अन्वेषणं परीक्षणम् अन्वीक्षिकी एवं प्रकारेण भवन्तः अत्र उपस्थापितवन्तः। अन्वीक्षिकी विद्या प्रमाणैः अर्थपरीक्षणं न्यायः इति न्यायस्य निर्वचनं वा न्यायस्य व्युत्पत्तिः भवन्तः उक्तवन्तः। तत्र न्यायशास्त्रस्य ये 5 अध्यायाः सन्ति तत्र आह्निकानि सन्ति, 528 सूत्राणि सन्ति। वात्सायन भवति भाष्यकारः, उद्योतकारः, वार्तिककारः, सूत्रकारः गौतमः एवं प्रकारेण न्यायशास्त्रस्य इतिहासम् अत्र भवन्तः उपस्थापितवन्तः। तत्र संक्षेप स्वार्थानुमानम् अनन्तरं भवति परार्थानुमानम्। परार्थानुमानस्य कृते तत्र 5 अवयवाः प्रतिज्ञा हेतु उदाहरण उपनय निगमनम्। तत्र प्रतिज्ञा भवति तत्र आगम शब्द प्रमाणम्, हेतु भवति अनुमान प्रमाणम्, उदाहरणं भवति प्रत्यक्ष प्रमाणम्, उपनय भवति उपमान प्रमाणम् एवं प्रकारेण तत्र भवन्तः उक्तवन्तः। तत्र पर्वतो बह्निमान धूमात् तत्र एवं प्रकारेण अत्र उदाहरणमपि भवन्तः उक्तवन्तः। पुनश्च हेत्वाभास विषये अपि अत्र भवन्तः उक्तवन्तः। यथा उदाहरणम् अग्निः अनुष्णः कार्यत्वात् जलवत्, तत्र न्यायस्य आभासः इत्यत्र वर्तते, अर्थात् न तु प्रकृत न्यायः। पुनश्च यथा नरशिर कपालः शुचिः प्राण्यङ्गत्वात् शङ्खवत्, अत्र आगम विरोधी वशात् अत्र शुद्धम् अनुमानं भवितुं नार्हति। तत्र न्यायशास्त्रस्य बहुविधं नामानि भवन्तः अत्र उल्लिखितवन्तः। तत्र नीयते विवक्षितार्थ सिद्धिः इति न्यायः। तत्र विद्या चतुष्टयी इति प्राचीनाः वदन्ति, त्रयी पदेन वेदस्य ग्रहणं भवति। तत्र प्रस्थान भेदात् शास्त्र भेदः एवं प्रकारेण भवन्तः उक्तवन्तः। 16 पदार्थाः अस्मिन् प्रसङ्गे तत्र भवन्तः काणादं पाणिनीयं च सर्वशास्त्रोपकारकम् एवं प्रकारेण भवन्तः उक्तवन्तः। पुनश्च मोहं ऋणद्धि विमलीकुरुते च बुद्धिम् एवं प्रकारेण तत्र वेङ्कटाध्वरी इति महोदयस्य न्याय प्रशंसामपि अत्र भवन्तः उक्तवन्तः। तत्र प्रदीपः सर्वविद्यानाम्, उपायः सर्वकर्मणाम्, आश्रयः सर्वधर्माणां, शश्वदान्वीक्षिकी मता अपि अत्र न्यायशास्त्रस्य प्रशंसा वर्तते। तत्र प्राचीन नव्य न्यायभेदेन तत्र न्यायशास्त्रं द्विविधम्। लक्षण प्रमाणाभ्यां वस्तुसिद्धिः एवं प्रकारेण भवन्तः तत्र उक्तवन्तः। बह्नि कथं न्यायशैल्या अस्माकं छात्राणां शाब्दबोधः कथं कर्तव्यः न्यायशैल्या, एतत्तु
मनोरमा व्याख्या भवन्तः अत्र भवद्भिः उपस्थापिता। अहं तु व्याकरणस्य छात्र, परन्तु मम न्यायशास्त्रे महान् आग्रह वर्तते। भवन्तः यथा उक्तवन्तः, यथा बह्नि भवति विषयता तत्र वर्तते, बह्नि द्रव्यं तत्र द्रव्य धर्म अपि तत्र वर्तते। बह्निनिष्ठ विषयता, बह्नित्व धर्म अवच्छिन्न बह्नित्व प्रकारता अत्र भासते। एवं प्रकारेण न्यायशास्त्रतः कथं शाब्दबोध भवति, न्यायशास्त्रं न कठिनम् इति भवन्तः उक्तवन्तः। पुनश्च न्यायशास्त्रे जे षोडश पदार्थाः स्वीकृताः, तर्हि प्रश्नः यदि भवेत् षोडश पदार्थाः कथं न, तत्र मुक्ति उपयोगिनः एते षोडश पदार्थाः। पुनश्च असाधारणं कारणं करणम् इति विषये तत्र करणस्य प्रमायः करणं प्रमाणम् इति विषये भवन्तः प्रमायः करणं नाम किम्, असाधारणं कारणं करणम् इति विषये भवन्तः सम्यक् आलोचितवन्तः। मन्ये अत्र ये अस्माकं सर्वे शोधछात्राः सन्ति, मार्गनिर्देशकाः सन्ति, तेषां महान् उपकारः भविष्यति इत्यत्र नास्ति सन्देहस्य लेशः। इति हेतु भवन्तः बहु समयं दत्वा अस्माकं छात्राणां कृते महान् उपकारः कृतवन्तः। इति हेतुः व्यासश्री परिवार पक्षतः अहं साधुवादं कृतज्ञतां विनिवेदयामि। पुनः भवतां चरणकमलयोः नतिततिः विनिवेदयामि। धन्यवाद। अत्र अस्माकं अत्र बहवः विद्वांसः, बहवः छात्राः अत्र संयोजिताः सन्ति। यथा अत्र तिरुपतितः श्री ललिताराणी महोदयाः, चंदन महांती, देवव्रत बेरा, डॉक्टर सुनेली देई गंगाधर मेहर विश्वविद्यालयतः, पुनश्च प्रशांत कुमार पंडा, सुनीता बर्मन महोदया, अस्माकं धर्मशास्त्रे धुरीणः प्रकाश चंद्र मिश्र महोदयाः, फरीदा मोल्ला, गतिकृष्ण पाणिग्राही महोदया झारखंडतः, GS चौधरी महोदयाः अस्माकं आजीवन सदस्याः अत्र सदैव अत्र संयोजिताः सन्ति। हरिश्चंद्र होत्रुपादाः, तत्र नारायण नंबोदरी महोदयाः केरलतः संयोजिताः सन्ति। प्रशांत कुमार त्रिपाठी महोदयाः, अस्माकम् आचार्याः प्रमोद चंद्र मिश्र महोदयाः, पूर्णचंद्र उपाध्याय महोदयाः, शीश मोहम्मद महोदयाः, तथा च अस्माकम् अस्य कार्यक्रमस्य निर्देशकः उमाकान्त पंडा महोदयाः अत्र संयोजिताः सन्ति। अत्र उपस्थितेभ्यः सर्वेभ्यः व्यासश्री परिवार पक्षतः साधुवादं, धन्यवादं, कृतज्ञतां च विनिवेदयामि। इदानीम् आगामिनि भानुवासरे कः कार्यक्रमः भविष्यति यदि काचित् सूचना वर्तते तर्हि इदानीम् अहम् अनुरुन्धे अस्माकं समन्वयक महोदयान् ते अत्र कृपया सूचयन्तु। आचार्याः। अनम्यूट करन्तु। धन्यवादाः। अस्माकं प्रशांत कुमार महला महोदया भवतां कृते धन्यवाद वाक्यं व्याहरामः। अस्माभिः एव नवीनतया न्यायशास्त्रस्य अनुमाने ये पंच अवयवाः सन्ति कथं गवेषणायामपि नियोजयितुं वयं तावत् शक्नुमः, तदर्थमेव सम्यक् सूचना आचार्यैः प्रदत्ता। अपि च न्यायस्य लक्षणं, प्रमायाः लक्षणं कथं सर्वत्रैव योजयितुं शक्यते, तदर्थं सूचना प्रदत्ता। अतः आचार्याणां चरणकमले नतिदतिः समर्प्यते। आगामिनि भानुवासरे अस्माकं के शंकर नारायण महोदया ग्रंथलिपि मुररीकृत्य वदिष्यन्ति। अतः वयम् अवश्यमेव श्रुष्यामः। पाण्डुलिपि मध्ये ग्रंथलिपि महत्वपूर्ण भूमिकां गृह्णाति। अतः ग्रंथलिपि विषये तेषाम् आचार्याणामेव व्याख्यानं वयं श्रुष्यामः। इदानीं शान्तिपाठस्य कालः। अहम् अनुरुन्धे अस्माकम् उमाकान्त पंडा महोदयाः एव शान्तिमन्त्रम् उपस्थापयन्तु। ओम परमात्मने नमः। ओम देवो शांति अंतरिक्षम शांति पृथिवी शांति रापः शांति ओषधय शांति वनस्पतय शांति विश्वे देवाः शांति ब्रह्म शांति सर्वं शांति शांतिरेव शांति सामा शांतिरेधि। ओम शांति शांति शांति। ओम सर्वेभ्यो नमो नमः। अस्तु, सर्वे अनम्यूट कुर्वन्तु। विश्वकल्याणार्थमेव
प्रार्थनां करिष्यामः। सर्वे ओम सर्वेभ्यो नमो नमः। संधानम जयतु व्यासाय नमः। जयतु व्यासाय नमः। सर्वेभ्यो नमो नमः। ज्येष्ठा भगिनी सर्वेभ्यो नमो नमः। सर्वेभ्यो नमो नमः। देवशिष्ट पुनः